नयनो चंद्रो आदित्यांतिष्ठतां ललाटे विश्वक्सेनन्तमास्ते। ओम श्री महागणाधिपतये नमः। ब्रह्मशिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामासिद्धे। पदं वक्रतुण्डं च एकदन्तं तेकं सुधीयङ्कुष्ठपिङ्गाक्षं गजभक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च पूर्णवर्णं तदाष्टमं नवं बालचन्द्रं दशमन्तविनायकम् एकादशं गणपतिं भारसन्तुगजाननं द्वादशैतानि नामानि निसन्ध्यां पठे नरः पञ्चविघ्नभयन्तस्य सर्वसिद्धिकरप्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिं जपते गणपतिस्तोत्रमासंवत्सरेण सिद्धिं च लभते न संशया। अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वाया समर्पयेत् तस्य विद्यात् भवेत् सर्वगणेशस्य प्रसादतः। गजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। शिवो नाम रूपाभ्यां या देवी सर्वमङ्गलम् तयोः संस्मरणा नित्यं श्रुतो जयमङ्गलं। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दयोबलं तदेव लक्ष्मे प्रियङ्गे स्मरामि। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रीशैलेशदयापात्रं देवत्यादिगुणानवं यतेन्द्रं प्रणं वन्दे रम्यजामातरं मुनिं। लक्ष्मीं नादसमारम्भां नादयामनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। लाभस्तेषां जयस्तेषां कुजस्तेषां पराभव एषा विद्धिरस्सामहृदयस्थो जनार्दन। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। नक्षत्रं తీసుకొని ఆ మూలకుని ओम लक्ष्मीनारायणाभ्यां नमः। ओम उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचेपुरन्दराभ्यां नमः। अरुन्धती वशिष्ठाभ्यां नमः। सीतारामाभ्यो नमः। मातापितृभ्यो नमः। सर्वेभ्यो महाजनेभ्यो नमः। आचम्यां ग्लास कत्तुकोंडि आचम्यां केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय दोक्षदाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः। दीपं में अक्षंतले దండం పెట్టండి। इंधो शुद्धि ज्ञानार्थः शुद्धे वृत्तानिकसे शुद्धोपतः ब्राह्मणे ब्राह्मणेशाद्गं शुद्धं प्रियोना पवित्रेणः आत्माने प्रन्तया सदा शिवो सहस्रधारेण पाण्यमन्तो भवन्तो मा प्रजापतिं पवित्रां शितयुद्धोदकं हिरण्यं तेन ब्रह्मवित्तं पुण्यं ब्रह्महे पुनरभिः इन्द्रासविति सह महापुण्यवन्तः सोमासुस्तावरणो समस्तः यमराज्यो प्रवृत्ति पुनः जातः इतः मोर्चयन्तु पुनता इच्छम् इति मोर्चयन्तं कृत्वा प्राच्यन्दिशि देवतावृत्तेभ्यो मोर्चयन्तं दक्षिणदिशः। ఆ కొన్ని నీళ్లు అవి తీసుకో ఈ మేంది తీసుకొని ఒకసారి చల్లు ఇక్కడ అన్నింటినీ చదువు ఒకసారి మొత్తం చుట్టూ తిరిగి జగదే అగ్నే తిష్టతః హృదయే శివే తిష్టతః పుష్టే శిఖాయాం వామదేవా తిష్టन्तः పృష్ఠే పినాకే తిష్టతః పురతా శూలే తిష్టन्तः పార్శ్వో శివశంకరాం తిష్టతాం సర్వతో వాయుః తిష్టతః తతో భై సర్వో అగ్నిద్వారా ప్రవృతా తిష్టन्तो సర్వేంగే సర్వదేవతా ఏతస్థానాం తిష్టन्तు మాం రక్షन्तు। అక్షంతలన్నీ పోయేటట్టు మాం రక్షन्तు। ఇప్పుడు ఎర్రతోటి నీళ్ళు కలుపుకున్నాయి కదా అవి పోయండి ఫస్ట్। ఓం అగ్నిర్మేవాచస్థితః వాగ్దేవదయమ్మని ఇక మళ్ళీ కడుగు కింద పెట్టండి। ఇప్పుడు పోయండి। ఓం అగ్నిర్మేవాచస్థితః వాగ్దేవదయమ్మహే అహమమృతే అమృతం బ్రహ్మణిః వాయుర్మే ప్రాణశ్చితః ప్రాణో హృదయమ్మహే अहममृते अमृतं ब्रह्मणिः सूर्या मे चक्षुर्श्रितः चक्षुर्हृदयemmहे अहममृते अमृतं ब्रह्मणिः।